जन्म कर्म च मे दिव्यम् एवं यो वेत्ति तत्त्वतः। त्यक्त्वा देहं पुनर्जन्म नैति मामेति सोऽर्जुन। जन्म कर्म च मे दिव्यम्। जन्म कर्म च मे दिव्यम् एवं यो वेत्ति तत्त्वतः। एवं यो वेत्ति तत्त्वतः। त्यक्त्वा देहं पुनर्जन्म। त्यक्त्वा देहं पुनर्जन्म नैति मामेति सोऽर्जुन। नैति मामेति सोऽर्जुन।